हरि बोला, हरि हरि बोला, हरि हरि बोला। पश्यन्तात्मानवस्थितौ चक्रो प्राकृतात्मानो नैन पश्यन्ति चेतसः गदादित्वं गतं तेजो जगदभासयतेऽखिलो यच्छं रामसि यच्चाग्नो तत्तेजो विद्धिमामगौ कामाविश्वच भूतानि धारयामहमोजसा उष्णामीचौषधिः सर्वा सोमभूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनं देहमाश्रितः प्राणपानः समायुक्ता पचमन्यं चतुर्विधौ सर्वश्च चाहं हृदि सन्निविष्टो मतस्पतिज्ञानपपोहनं च वेदैश्च सर्वैरहमेव विद्यो वेदान्तकृद्वेदविदेव चाहो द्वावैवो पुरुषो